लोककल्याणार्थं सालंकृत सहिरण्योदक कन्यादानं करिष्ये सुगन्धकुसुमाक्षतनूतन वस्त्रादिभिरलङ्कृत्य हिरण्यगर्भगिति मन्त्रेण कुशपुष्पाक्षतसहितं हिरण्यफलोदकं गृहीत्वा ॐ हिरण्यगर्भः समवर्तदाग्रे भूतस्य जातः पतिरेक आसीत् राधारमुदे मां कस्मै देवाय हविषा अतः कन्यादानमन्त्राः कन्यां कनकसम्पन्नां कनकाभरणैर्युता दास्यामि विष्णवे तुभ्यं विष्णुलोके जिगीषया कन्ये मे कृतो भूयात् कन्ये मे देवी पार्श्वयो कन्ये मे सर्वतो भूयात् तद्दानं मोक्षमाप्नुयात् विश्वम्भरः पञ्चभूताः साक्षिणः सर्वदेवताः इमां कन्यां प्रदास्यामि पितॄणां तारणाय वै कन्यां सालङ्कृतां साध्वीं सुशीलाय सुधीमते प्रयतोऽहं प्रदास्यामि धर्मकामार्थसिद्धये कन्यादानसाद्गुण्यार्थं सालग्रामगोभूहिरण्यदानादि षोडश महादानानि करिष्ये सालग्रामशिलाचक्रे भुवनानि चतुर्दश यस्मात् तस्मात् शिवं मे स्यात् शान्तिं प्रयच्छ मे गवामङ्गेषु तिष्ठन्ति भुवनानि चतुर्दश यस्मात् तस्मात् शिवं मे स्यात् शान्तिं प्रयच्छ मे सर्वसस्याश्रया भूमिः वराहेण समुद्धृता अनन्तपुण्यफलदाम् अतः शान्तिं प्रयच्छ मे हिरण्यगर्भगर्भस्थं हेमबीजं विभावसो अनन्तपुण्यफलदमतः शान्तिं प्रयच्छ मे ॐ देवस्य त्वासविदः प्रसवेश्विनार्बाहुभ्याम् हस्ताभ्यां प्रतिगृह्णामि वस्त्रे प्रतिगृह्णातु यं सीता मम सुता सह धर्मचरीतव प्रतीच्छचैनां भद्रन्ते पाणिं गृह्णीष्व पाणिना